अथैकादशाधिकशततमः सर्गः। वसिष्ठः स तदा राममुक्त्वा राजपुरोहितः अब्रवीद्धर्मसंयुक्तम् पुनरेवापरम् वचः। पुरुषस्येह जातस्य भवन्ति गुरवः सदा आचार्यश्चैव काकुत्स्थपिता माता च राघवा। पिता ह्येनम् जनयति पुरुषम् पुरुषर्षभा प्रज्ञाम् ददाति चाचार्यस्तस्मात् स गुरुरुच्यते। स तेऽहम् पितुराचार्यस्तव चैव परन्तप मम त्वम् वचनम् कुर्वन्नातिवर्तेः सताम् गतिम्। इमा हि ते परिषदो ज्ञातयश्च नृपास्तथा एषु तात चरन् धर्मम् नातिवर्तेः सताम् गतिम्। वृद्धाया धर्मशीलाया मातुर्नार्हस्य वर्तितुम् अस्या हि वचनम् कुर्वन्नातिवर्तेः सताम् गतिम्। भरतस्य वचः कुर्वन् याचमानस्य राघवा आत्मानम् नातिवर्तेस्त्वम् सत्यधर्मपराक्रमा। एवम् मधुरमुक्तः स गुरुणा राघवः स्वयम् प्रत्युवाच समासीनम् वसिष्ठम् पुरुषर्षभः। यन्मातापितरौ वृत्तम् तनये कुरुतः सदा न सुप्रतिकरम् तत्तु मात्रा पित्रा च यत्कृतम्। यथाशक्तिप्रदानेन स्वापनोच्छादनेन च नित्यम् च प्रियवादेन तथा संवर्धनेन च। स हि राजा दशरथः पिता जनयिता मम आज्ञापयन्मान्यत्तस्य न तन्मिथ्या भविष्यति। एवमुक्तस्तु रामेण भरतः प्रत्यनन्तरम् उवाच विपुलो रस्कः सूतम् परमदुर्मनाः। इह तु स्थण्डिले शीघ्रम् कुशानास्तरसारथे आर्यम् प्रत्युपवेक्ष्यामि यावन्मे सम्प्रसीदति। निराहारो निरालोको धनहीनो यथा द्विजः शये पुरस्ताच्छालायाम् यावन्माम् प्रतियास्यति। स तु राममवेक्षन्तम् सुमन्त्रम् प्रेक्ष्य दुर्मनाः कुशोत्तरमुपस्थाप्य भूमावेवास्थितः स्वयम्। तमुवाच महातेजा रामो राजर्षिसत्तमः किम् माम् भरत कुर्वाणम् तात प्रत्युपवेक्ष्यसे। ब्राह्मणो ह्येकपार्श्वेन नरान् रोद्धुमिहार्हति न तु मूर्धाभिषिक्तानाम् विधिः प्रत्युपवेशने। उत्तिष्ठ नरशार्दूल हि त्वैतद्दारुणम् व्रतम् पुरवर्यामितः क्षिप्रमयोध्याम् याहि राघव। आसीनस्त्वेव भरतः पौरजानपदम् जनम् उवाच सर्वतः प्रेक्ष्य किमार्यम् नानुशासथ। ते तदोचुर्महात्मानम् पौरजानपदा जनाः काकुत्स्थमभिजानीमः सम्यग् वदति राघवः। एषोऽपि हि महाभागः पितुर्वचसि तिष्ठति अत एव न शक्ता स्मो व्यावर्तयितुमञ्जसा। तेषामाज्ञाय वचनम् रामो वचनमब्रवीत् एवम् निबोध वचनम् सुहृदाम् धर्मचक्षुषाम्। एतच्चैवोभयम् श्रुत्वा सम्यक् सम्पश्य राघव। उत्तिष्ठ त्वम् महाबाहो माम् च स्पृश तथोदकम्। अथोत्थाय जलम् स्पृष्ट्वा भरतो वाक्यमब्रवीत् शृण्वन्तु मे परिषदो मन्त्रिणः शृणुयुस्तथा। न याचे पितरम् राज्यम् नानुशासामि मातरम् एवम् परमधर्मज्ञम् नानुजानामि राघवम्। यदि त्ववश्यम् वस्तव्यम् कर्तव्यम् च पितुर्वचः अहमेव निमत्स्यामि 14 वने समाः। धर्मात्मा तस्य सत्येन भ्रातुर्वाक्येन विस्मितः उवाच रामः सम्प्रेक्ष्य पौरजानपदम् जनम्। विक्रीतमाहितम् क्रीतम् यत्पित्रा जीवता मम न तल्लोपयितुम् शक्यम् मया वा भरतेन वा। उपाधिर्न मया कार्यो वनवासे जुगुप्सितः युक्तमुक्तम् च कैकेय्या पित्रा मे सुकृतम् कृतम्। जानामि भरतम् क्षान्तम् गुरुसत्कारकारिणम् सर्वमेवात्र कल्याणम् सत्यसन्धे महात्मनि। अनेन धर्मशीलेन वनात् प्रत्यागतः पुनः
भ्रात्रा सह भविष्यामि पृथिव्याः पतिरुत्तमः वृतो राजा हि कैकेय्या मया तद्वचनम् कृतम् अनृतान्मोचयानेन पितरन्तम् महीपतिम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 11अधिकशततमः सर्गः।